ଭକ୍ଷଣ କରିବ ନାହିଁ, ଜଳଠାରେ ଗାଧୋଇବ, ଆସନ ଉପରେ ଆସନ ବିଷୟରେ ବସିବ ନାହିଁ, ସ୍ତ୍ରୀମାନଙ୍କ ମଧ୍ୟରେ ବସିବ ନାହିଁ, ବିଦ୍ୟା କହିବ ନାହିଁ, କୌଣସି ପଦାର୍ଥ କେହି ନଦେଲେ ଗ୍ରହଣ କରିବ ନାହିଁ, ସ୍ମୃତି ଲିଖନ ଜନ୍ମ ନିୟମ ଆଚରଣ କରିବ। ଆରେ ଏଠି କଣ ଆସୁନ? ଆଉ କାହାର ଉଠା? ତମ କାହାର ଯିବ? ଆରେ ଝିଅ କଣ କରୁ? ଝିଅ, ଝିଅ କଣ? ଝିଅ, ଝିଅ କଣ ଦେ? ଆରେ ଇଏ କଣ କହୁଛି ତାଙ୍କର? ନମସ୍କାର ମାଧବ, ମାଧବ ବାକ୍ୟ, ମାଧବ, ମାଧବ ହରି ମାଧବ, ହେ ମାଧବ, ରହିଥା, ଭିଡ଼ିଓ କରୁଛି। ରହିଥା, ଭିଡ଼ିଓ କରୁଛି। ଖାଇଛୁ ଟି? କର୍ମଣି ଶ୍ରୀରତୁ ତମ ଦିବାକର ଶୁଭ ନମସ୍କାର କରି ରଖିଦିଅ। ଟିକେ ଟିକେ ଦିଅ, ଟିକେ ଦିଅ। स्वाहा ब्रह्मणे स्वाहा, सदेवे स्वाहा, ओम प्रजापतये स्वाहा, इंद्रदेवे स्वाहा, ऋषिभ्य स्वाहा, यदायु स्वाहा, यदायु स्वाहा, ओम हनुमतये स्वाहा, पृथिव्यै स्वाहा, ओम अग्नये स्वाहा, ओम दिवे स्वाहा, ओम सूर्याय स्वाहा, ओम दिगभ्य स्वाहा, ओम नमसे स्वाहा, ओम आज ओम ब्रह्मणे स्वाहा, सदेवे स्वाहा इति अंतरिक्षाय स्वाहा, अंतरिक्षा वायव्य स्वाहा, इदं वायव्ये, ब्रह्मणे स्वाहा इदं ब्रह्मणे, सदेवे स्वाहा इदं सदेव्यः, पृथिवी स्वाहा इदं पृथिवी पृथिवे, अग्ने स्वाहा इदं अग्नये, ब्रह्मणे स्वाहा इदं ब्रह्मणे, सदेवे स्वाहा इदं सदेव्यः, दिवे स्वाहा इदं सूर्ये, सूर्याय स्वाहा इदं सूर्याय, ब्रह्मणे स्वाहा इदं अल्प अल्प खेते, ब्रह्मणे स्वाहा इदं ब्रह्मणे, सदेवे स्वाहा इदं सदेव्यः, दिगभ्यः स्वाहा दिगभ्यः, सदेवे स्वाहा चन्द्रमसे, ब्रह्मणे स्वाहा इदं ब्रह्मणे, सदेवे स्वाहा इदं सदेव्यः, प्रजापतये स्वाहा, दिवेभ्यः स्वाहा, पतिभ्यः स्वाहा, सदाय स्वाहा, यदाय स्वाहा, सरस्वतये स्वाहा, हनुमतये स्वाहा, ओम भू स्वाहा इदं भू, भुव स्वाहा इदं भुवः, भुव स्वाहा इदं स्वः, भूर्भुवः स्वः, भूर्भुवः स्वः, पूर्णेऽग्नि स्वाहा इदं अग्निनायः, अर्धेऽग्नि स्वाहा इदं अग्निनायः, यज्ञे स्वाहा इदं अग्निनायः, भुवः ब्रह्मः अग्निनायः, भूतस्वाहा प्रजापतये स्वाहा, प्रजापतये अग्निः सूत्रकृते स्वाहा, अग्निः सूत्रकृते मोक्षाय। ରିଙ୍କି ନାନୀ ସେଇଠି ବସିଛନ୍ତି। আরে রাহাবে বললে আর সেটা কোন বাড়ি ধরেছি? ওম।